हरिः ॐ। अथ पुरुषो ह वै नारायणो कामयतः प्रजा सृजेह्येति। नारायणात् प्राणो जायते मनः सर्वेन्द्रियाणि च। खं वायुज्योतिरापपृथिवी विश्वस्य धारिणी। नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणातिन्द्रो जायते नारायणात् प्रजापतयः प्रजायन्ते। नारायणात् द्वादशादित्या रुद्रा वसवः सर्वाणि च छन्दागुंसि। नारायणात् देवसमुद्बध्यन्ते नारायणात् प्रवर्तन्ते नारायणे प्रलीयन्ते। अथ नित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः शक्रश्च नारायणः कालश्च नारायणः दिशश्च नारायणः विदिशश्च नारायणः अतश्च नारायणः ऊर्ध्वं च नारायणः अन्तर्बहिश्च नारायणः। नारायण एवेदकं सर्वं यद्भूतं यश्च भव्यं। निष्कलो निर्विकल्पको निरञ्जनो निराख्यातः शुद्धो देव एको नारायणः। न द्वितीयोऽस्ति कश्चित् य एवं वेद स विष्णुरेव भवति स विष्णुरेव भवति। ओमित्यग्रे व्याहरेत् नम इति पश्चात् नारायणायेत्युपरिष्टात् ओमित्येकाक्षरं नम इति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि। एतद्वै नारायणस्याष्टाक्षरं पदं यो ह वै नारायणस्याष्टाक्षरं पदमध्येति अनबभ्रवः सर्वमायुरेति। विन्दते प्राजापत्यं रायस्पौषङ्गोपत्यं ततोऽमृतत्वमश्नुते ततोऽमृतत्वमश्नुत इति। य एवं वेद प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकार मकार इति। तानेकधा समबरद्धदे दतोमिति। यमुक्त्वा मुच्यते योगी जन्मसंसारबन्धनात्। ॐ नमो नारायणायेति मन्त्रोपासकः वैकुण्ठभुवनलोकं गमिष्यति। तदिदं परं पुण्डरीकं विज्ञानकणं तस्माद्धदितावमात्रं ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो। सर्वभूतस्थमेकं नारायणं कारणरूपमकारं परं ब्रह्मो। एतदधर्वशिरो यो धीयते प्रातरधीयानो रात्रिकृतं पापं नाशयति। सायमधीयानो दिवसकृतं पापं नाशयति। माद्यन्ति नमादित्यभिमुखो धीयानः पञ्चपादक उपपादकात् प्रमुच्यते। सर्ववेदपारायण पुण्यं लभते।
नारायणसायुज्यमवाप्नोति नारायणसायुज्यमवाप्नोति य एवं वेद इत्युपनिषत्। हरिः ओम्।